श्रीयमाष्टक श्रीव्यास उवाच स्वपुरुषमभिवीक्ष्य पाशहस्तं वदति यमः किल तस्य कर्णमूले परिहरिमधुसूदन प्रपन्नान् प्रभुरहमन्यनृणां न वैष्णवानाम् अहममरगणार्चितेन धात्रा यम इति लोकहिताहिते नियुक्तः हरिगुरुविमुखान् प्रशास्मि मर्त्यान् हरिचरणप्रणतान् नमस्करोमि सुगतिमभिलसामि वासुदेवा दहमपि भागवते स्थितान्तरात्मा मधुवदवशगोऽस्मि न स्वतन्त्रः प्रभवति संयमने ममापि कृष्णः भगवति विमुखस्य नास्ति सिद्धिर् विषममृतं भवतीति नेदमस्ति वर्षशतमपि पच्यमानं व्रजति न काञ्चन तामयः कदाचित् न हि शशिकलु सच्छविः कदाचिद् विरमति नो रवितामुपैति चन्द्रः भगवति च हरावनन्यचेता वृषमलिनोऽपि विराजते मनुष्यः महदपि सुविचार्य लोकतत्त्वं भगवदुपास्तिमृतेन सिद्धिरस्ति सुरगुरुसदृढप्रसाददौतौ हरिचरणौ स्मरतापवर्गहेतुः शुभमिदमुपलभ्यमानुषत्वं सुकृतशतेन वृथेन्द्रियार्थहेतुः रमयति कुरुतेन मोक्षमार्गं दहयति चन्दनमाशुभस्महेतुः मुकुलितकरकुङ्मलैः सुरेन्द्रैः सतत नमस्कृतपादपङ्कजो यः अविहतगतये सनातनाय जगति जनिं हरते नमोऽग्रजाय यमाष्टकमिदं पुण्यं पठते यः शृणोति वा मुच्यते सर्वपापेभ्यो विष्णुलोकं स गच्छति इतीदमुक्तं यमवाक्यमुत्तमं मयाधुना ते हरिभक्तिवर्धनं पुनः प्रवक्ष्यामि पुरातनीं कथां भृगोस्तु पौत्रेण च या पुरा कृता। श्रीव्यास उवाच स्वपुरुषमभिवीक्ष्य पाशहस्तं वदति यमः किल तस्य कर्णमूले परिहरिमधुसूदन प्रपन्नान् प्रभुरहमन्यनृणां न वैष्णवानाम् अहममरगणार्चितेन धात्रा यम इति लोकहिताहिते नियुक्तः हरिगुरुविमुखान् प्रशास्मि मर्त्यान् हरिचरणप्रणतान् नमस्करोमि सुगतिमभिलसामि वासुदेवा दहमपि भागवते स्थितान्तरात्मा मधुवदवशगोऽस्मि न स्वतन्त्रः प्रभवति संयमने ममापि कृष्णः भगवति विमुखस्य नास्ति सिद्धिर् विषममृतं भवतीति नेदमस्ति वर्षशतमपि पच्यमानं व्रजति न काञ्चन तामयः कदाचित् न हि शशिकलु सच्छविः कदाचिद् विरमति नो रवितामुपैति चन्द्रः भगवति च हरावनन्यचेता वृषमलिनोऽपि विराजते मनुष्यः महदपि सुविचार्य लोकतत्त्वं भगवदुपास्तिमृतेन सिद्धिरस्ति सुरगुरुसदृढप्रसाददौतौ हरिचरणौ स्मरतापवर्गहेतुः शुभमिदमुपलभ्यमानुषत्वं सुकृतशतेन वृथेन्द्रियार्थहेतुः रमयति कुरुतेन मोक्षमार्गं
दहयति चन्दनमाशु भस्म हेतुः मुकुलितकरकुङ्मलैः सुरेन्द्रैः सतत नमस्कृतपादपङ्कजो यः अविहतगतये सनातनाय जगति जनिं हरते नमोऽग्रजाय यमाष्टकमिदं पुण्यं पठते यः शृणोति वा मुच्यते सर्वपापेभ्यो विष्णुलोकं स गच्छति इतीदमुक्तं यमवाक्यमुत्तमं मयाधुना ते हरिभक्तिवर्धनं पुनः प्रवक्ष्यामि पुरातनीं कथां भृगोस्तु पौत्रेण च या पुरा कृता। श्रीव्यास उवाच स्वपुरुषमभिवीक्ष्य पाशहस्तं वदति यमः किल तस्य कर्णमूले परिहरिमधुसूदनप्रपन्नान् प्रभुरहमन्यनृणां न वैष्णवानाम् अहममरगणार्चितेन धात्रा यम इति लोकहिताहिते नियुक्तः हरिगुरुविमुखान् प्रशास्मि मर्त्यान् हरिचरणप्रणतान् नमस्करोमि सुगतिमभिलसामि वासुदेवा दहमपि भागवते स्थितान्तरात्मा मधुवदवशगोऽस्मि न स्वतन्त्रः प्रभवति संयमने ममापि कृष्णः भगवति विमुखस्य नास्ति सिद्धिर् विषममृतं भवतीति नेदमस्ति वर्षशतमपि ह पच्यमानं व्रजति न काञ्चन तामयः कदाचित् न हि शशिकलु सच्छविः कदाचिद् विरमति नो रवितामुपैति चन्द्रः भगवति च हरावनन्यचेता वृषमलिनोऽपि विराजते मनुष्यः महदपि सुविचार्य लोकतत्त्वं भगवदुपास्तिमृतेन सिद्धिरस्ति सुरगुरुसदृढप्रसाददौतौ हरिचरणौ स्मरतापवर्गहेतुः शुभमिदमुपलभ्यमानुषत्वं सुकृतशतेन वृथेन्द्रियार्थहेतुः रमयति कुरुतेन मोक्षमार्गं दहयति चन्दनमाशु भस्म हेतुः मुकुलितकरकुङ्मलैः सुरेन्द्रैः सतत नमस्कृतपादपङ्कजो यः अविहतगतये सनातनाय जगति जनिं हरते नमोऽग्रजाय यमाष्टकमिदं पुण्यं पठते यः शृणोति वा मुच्यते सर्वपापेभ्यो विष्णुलोकं स गच्छति इतीदमुक्तं यमवाक्यमुत्तमं मयाधुना ते हरिभक्तिवर्धनं पुनः प्रवक्ष्यामि पुरातनीं कथां भृगोस्तु पौत्रेण च या पुरा कृता। श्रीव्यास उवाच स्वपुरुषमभिवीक्ष्य पाशहस्तं वदति यमः किल तस्य कर्णमूले परिहरिमधुसूदनप्रपन्नान् प्रभुरहमन्यनृणां न वैष्णवानाम् अहममरगणार्चितेन धात्रा यम इति लोकहिताहिते नियुक्तः हरिगुरुविमुखान् प्रशास्मि मर्त्यान् हरिचरणप्रणतान् नमस्करोमि सुगतिमभिलसामि वासुदेवा दहमपि भागवते स्थितान्तरात्मा मधुवदवशगोऽस्मि न स्वतन्त्रः प्रभवति संयमने ममापि कृष्णः भगवति विमुखस्य नास्ति सिद्धिर् विषममृतं भवतीति नेदमस्ति वर्षशतमपि ह पच्यमानं व्रजति न काञ्चन तामयः कदाचित्
न हि शशि खलु सच्छविः कदाचिदं विरमति नो रवितामुपैति चन्द्रः भगवति च हरावनन्यचेतां वृषमलिनोऽपि विराजते मनुष्यः महदपि सुविचार्य लोकतत्त्वं भगवदुपास्तिमृतेन सिद्धिरस्ति सुरगुरुसदृढप्रसाददौतौ हरिचरणौ स्मरतापवर्गहेतुः शुभमिदमुपलभ्यमानुषत्वं सुकृतशतेन वृथेन्द्रियार्थहेतुः रमयति कुरुतेन मोक्षमार्गं दहयति चन्दनमाशुभस्म हेतुः मुकुलितकरकुङ्मलैः सुरेन्द्रैः सतत नमस्कृतपादपङ्कजो यः अविहतगतये सनातनाय जगति जनिं हरते नमोऽग्रजाय यमाष्टकमिदं पुण्यं पठते यः शृणोति वा मुच्यते सर्वपापेभ्यो विष्णुलोकं स गच्छति इतीदमुक्तं यमवाक्यमुत्तमं मयाधुना ते हरिभक्तिवर्धनं पुनः प्रवक्ष्यामि पुरातनीं कथां भृगोस्तु पौत्रेण च या पुरा कृता। श्रीव्यास उवाच स्वपुरुषमभिवीक्ष्य पाशहस्तं वदति यमः किल तस्य कर्णमूले परिहरिमधुसूदनप्रपन्नान् प्रभुरहमन्यनृणां न वैष्णवानाम् अहममरगणार्चितेन धात्रा यम इति लोकहिताहिते नियुक्तः हरिगुरुविमुखान् प्रशास्मि मर्त्यान् हरिचरणप्रणतान् नमस्करोमि सुगतिमभिलसामि वासुदेवा दहमपि भागवते स्थितान्तरात्मा मधुवधवशगोऽस्मि न स्वतन्त्रः प्रभवति संयमने ममापि कृष्णः भगवति विमुखस्य नास्ति सिद्धिर् विषममृतं भवतीति नेदमस्ति वर्षशतमपि ह पच्यमानं व्रजति न काञ्चन तामयः कदाचित् न हि शशि खलु सच्छविः कदाचिदं विरमति नो रवितामुपैति चन्द्रः भगवति च हरावनन्यचेतां वृषमलिनोऽपि विराजते मनुष्यः महदपि सुविचार्य लोकतत्त्वं भगवदुपास्तिमृतेन सिद्धिरस्ति सुरगुरुसदृढप्रसाददौतौ हरिचरणौ स्मरतापवर्गहेतुः शुभमिदमुपलभ्यमानुषत्वं सुकृतशतेन वृथेन्द्रियार्थहेतुः रमयति कुरुतेन मोक्षमार्गं दहयति चन्दनमाशुभस्म हेतुः मुकुलितकरकुङ्मलैः सुरेन्द्रैः सतत नमस्कृतपादपङ्कजो यः अविहतगतये सनातनाय जगति जनिं हरते नमोऽग्रजाय यमाष्टकमिदं पुण्यं पठते यः शृणोति वा मुच्यते सर्वपापेभ्यो विष्णुलोकं स गच्छति इतीदमुक्तं यमवाक्यमुत्तमं मयाधुना ते हरिभक्तिवर्धनं पुनः प्रवक्ष्यामि पुरातनीं कथां भृगोस्तु पौत्रेण च या पुरा कृता। श्रीव्यास उवाच स्वपुरुषमभिवीक्ष्य पाशहस्तं वदति यमः किल तस्य कर्णमूले परिहरिमधुसूदनप्रपन्नान् प्रभुरहमन्यनृणां न वैष्णवानाम् अहममरगणार्चितेन धात्रा
यम इति लोकहिताहिते नियुक्तः हरिगुरुविमुखान् प्रशास्मि मर्त्यान् हरिचरणप्रणतान् नमस्करोमि सुगतिमभिलसामि वासुदेवा दहमपि भागवते स्थितान्तरात्मा मधुवदवशगोऽस्मि न स्वतन्त्रः प्रभवति संयमने ममापि कृष्णः भगवति विमुखस्य नास्ति सिद्धिर् विषममृतं भवतीति नेदमस्ति वर्षशतमपि ह पच्यमानं व्रजति न काञ्चनतामयः कदाचित् न हि शशिकलु सच्छविः कदाचिद् विरमति नो रवितामुपैति चन्द्रः भगवति च हरावनन्यचेता वृषमलिनोऽपि विराजते मनुष्यः महदपि सुविचार्य लोकतत्त्वं भगवदुपास्तिमृतेन सिद्धिरस्ति सुरगुरुसदृढप्रसाददौतौ हरिचरणौ स्मरतापवर्गहेतुः शुभमिदमुपलभ्यमानुषत्वं सुकृतशतेन वृथेन्द्रियार्थहेतुः रमयति कुरुतेन मोक्षमार्गं दहयति चन्दनमाशुभस्महेतुः मुकुलितकरकुङ्मलैः सुरेन्द्रैः सतत नमस्कृतपादपङ्कजो यः अविहतगतये सनातनाय जगति जनिं हरते नमोऽग्रजाय यमाष्टकमिदं पुण्यं पठते यः शृणोति वा मुच्यते सर्वपापेभ्यो विष्णुलोकं स गच्छति इतीदमुक्तं यमवाक्यमुत्तमं मयाधुना ते हरिभक्तिवर्धनं पुनः प्रवक्ष्यामि पुरातनीं कथां भृगोस्तु पौत्रेण च या पुरा कृता। श्रीव्यास उवाच स्वपुरुषमभिवीक्ष्य पाशहस्तं वदति यमः किल तस्य कर्णमूले परिहरिमधुसूदनप्रपन्नान् प्रभुरहमन्यनृणां न वैष्णवानाम् अहममरगणार्चितेन धात्रा यम इति लोकहिताहिते नियुक्तः हरिगुरुविमुखान् प्रशास्मि मर्त्यान् हरिचरणप्रणतान् नमस्करोमि सुगतिमभिलसामि वासुदेवा दहमपि भागवते स्थितान्तरात्मा मधुवदवशगोऽस्मि न स्वतन्त्रः प्रभवति संयमने ममापि कृष्णः भगवति विमुखस्य नास्ति सिद्धिर् विषममृतं भवतीति नेदमस्ति वर्षशतमपि ह पच्यमानं व्रजति न काञ्चनतामयः कदाचित् न हि शशिकलु सच्छविः कदाचिद् विरमति नो रवितामुपैति चन्द्रः भगवति च हरावनन्यचेता वृषमलिनोऽपि विराजते मनुष्यः महदपि सुविचार्य लोकतत्त्वं भगवदुपास्तिमृतेन सिद्धिरस्ति सुरगुरुसदृढप्रसाददौतौ हरिचरणौ स्मरतापवर्गहेतुः शुभमिदमुपलभ्यमानुषत्वं सुकृतशतेन वृथेन्द्रियार्थहेतुः रमयति कुरुतेन मोक्षमार्गं दहयति चन्दनमाशुभस्महेतुः मुकुलितकरकुङ्मलैः सुरेन्द्रैः सतत नमस्कृतपादपङ्कजो यः अविहतगतये सनातनाय जगति जनिं हरते नमोऽग्रजाय यमाष्टकमिदं पुण्यं पठते यः शृणोति वा मुच्यते सर्वपापेभ्यो
विष्णुलोकं स गच्छति इतीदमुक्तं यमवाक्यमुत्तमं मयाधुना ते हरिभक्तिवर्धनं पुनः प्रवक्ष्यामि पुरातनीं कथां भृगोस्तु पौत्रेण च या पुरा कृता। श्रीव्यास उवाच स्वपुरुषमभिवीक्ष्य पाशहस्तं वदति यमः किल तस्य कर्णमूले परिहरिमधुसूदनप्रपन्नान् प्रभुरहमन्यनृणां न वैष्णवानाम् अहममरगणार्चितेन धात्रा यम इति लोकहिताहिते नियुक्तः हरिगुरुविमुखान् प्रशास्मि मर्त्यान् हरिचरणप्रणतान् नमस्करोमि सुगतिमभिलसामि वासुदेवा दहमपि भागवते स्थितान्तरात्मा मधुवधवशगोऽस्मि न स्वतन्त्रः प्रभवति संयमने ममापि कृष्णः भगवति विमुखस्य नास्ति सिद्धिर् विषममृतं भवतीति नेदमस्ति वर्षशतमपि ह पच्यमानं व्रजति न काञ्चन तामयः कदाचित् न हि शशिकलु सच्छविः कदाचिद् विरमति नो रवितामुपैति चन्द्रः भगवति च हरावनन्यचेता वृषमलिनोऽपि विराजते मनुष्यः महदपि सुविचार्य लोकतत्त्वं भगवदुपास्तिमृतेन सिद्धिरस्ति सुरगुरुसदृढप्रसाददौ हरिचरणौ स्मरतापवर्गहेतुः शुभमिदमुपलभ्यमानुषत्वं सुकृतशतेन वृथेन्द्रियार्थहेतुः रमयति कुरुतेन मोक्षमार्गं दहयति चन्दनमाशुभस्म हेतुः मुकुलितकरकुङ्मलैः सुरेन्द्रैः सतत नमस्कृतपादपङ्कजो यः अविहतगतये सनातनाय जगति जनिं हरते नमोऽग्रजाय यमाष्टकमिदं पुण्यं पठते यः शृणोति वा मुच्यते सर्वपापेभ्यो विष्णुलोकं स गच्छति इतीदमुक्तं यमवाक्यमुत्तमं मयाधुना ते हरिभक्तिवर्धनं पुनः प्रवक्ष्यामि पुरातनीं कथां भृगोस्तु पौत्रेण च या पुरा कृता। श्रीव्यास उवाच स्वपुरुषमभिवीक्ष्य पाशहस्तं वदति यमः किल तस्य कर्णमूले परिहरिमधुसूदनप्रपन्नान् प्रभुरहमन्यनृणां न वैष्णवानाम् अहममरगणार्चितेन धात्रा यम इति लोकहिताहिते नियुक्तः हरिगुरुविमुखान् प्रशास्मि मर्त्यान् हरिचरणप्रणतान् नमस्करोमि सुगतिमभिलसामि वासुदेवा दहमपि भागवते स्थितान्तरात्मा मधुवधवशगोऽस्मि न स्वतन्त्रः प्रभवति संयमने ममापि कृष्णः भगवति विमुखस्य नास्ति सिद्धिर् विषममृतं भवतीति नेदमस्ति वर्षशतमपि ह पच्यमानं व्रजति न काञ्चन तामयः कदाचित् न हि शशिकलु सच्छविः कदाचिद् विरमति नो रवितामुपैति चन्द्रः भगवति च हरावनन्यचेता वृषमलिनोऽपि विराजते मनुष्यः महदपि सुविचार्य लोकतत्त्वं भगवदुपास्तिमृतेन सिद्धिरस्ति सुरगुरुसदृढप्रसाददौ हरिचरणौ स्मरतापवर्गहेतुः
शुभमिदमुपलभ्यमानुषत्वं सुकृतशतेन वृथेन्द्रियार्थहेतुः रमयति कुरुतेन मोक्षमार्गं दहयति चन्दनमाशुभस्म हेतुः मुकुलितकरकुङ्मलैः सुरेन्द्रैः सतत नमस्कृतपादपङ्कजो यः अविहतगतये सनातनाय जगति जनिं हरते नमोऽग्रजाय यमाष्टकमिदं पुण्यं पठते यः शृणोति वा मुच्यते सर्वपापेभ्यो विष्णुलोकं स गच्छति इतीदमुक्तं यमवाक्यमुत्तमं मयाधुना ते हरिभक्तिवर्धनं पुनः प्रवक्ष्यामि पुरातनीं कथां भृगोस्तु पौत्रेण च या पुरा कृता। श्रीव्यास उवाच स्वपुरुषमभिवीक्ष्य पाशहस्तं वदति यमः किल तस्य कर्णमूले परिहरिमधुसूदनप्रपन्नान् प्रभुरहमन्यनृणां न वैष्णवानाम् अहममरगणार्चितेन धात्रा यम इति लोकहिताहिते नियुक्तः हरिगुरुविमुखान् प्रशास्मि मर्त्यान् हरिचरणप्रणतान् नमस्करोमि सुगतिमभिलसामि वासुदेवा दहमपि भागवते स्थितान्तरात्मा मधुवदवशगोऽस्मि न स्वतन्त्रः प्रभवति संयमने ममापि कृष्णः भगवति विमुखस्य नास्ति सिद्धिर् विषममृतं भवतीति नेदमस्ति वर्षशतमपि ह पच्यमानं व्रजति न काञ्चन तामयः कदाचित् न हि शशिकलु सच्छविः कदाचिद् विरमति नो रवितामुपैति चन्द्रः भगवति च हरावनन्यचेता वृषमलिनोऽपि विराजते मनुष्यः महदपि सुविचार्य लोकतत्त्वं भगवदुपास्तिमृतेन सिद्धिरस्ति सुरगुरुसदृढप्रसाददौतौ हरिचरणौ स्मरतापवर्गहेतुः शुभमिदमुपलभ्यमानुषत्वं सुकृतशतेन वृथेन्द्रियार्थहेतुः रमयति कुरुतेन मोक्षमार्गं दहयति चन्दनमाशुभस्म हेतुः मुकुलितकरकुङ्मलैः सुरेन्द्रैः सतत नमस्कृतपादपङ्कजो यः अविहतगतये सनातनाय जगति जनिं हरते नमोऽग्रजाय यमाष्टकमिदं पुण्यं पठते यः शृणोति वा मुच्यते सर्वपापेभ्यो विष्णुलोकं स गच्छति इतीदमुक्तं यमवाक्यमुत्तमं मयाधुना ते हरिभक्तिवर्धनं पुनः प्रवक्ष्यामि पुरातनीं कथां भृगोस्तु पौत्रेण च या पुरा कृता। श्रीव्यास उवाच स्वपुरुषमभिवीक्ष्य पाशहस्तं वदति यमः किल तस्य कर्णमूले परिहरिमधुसूदनप्रपन्नान् प्रभुरहमन्यनृणां न वैष्णवानाम् अहममरगणार्चितेन धात्रा यम इति लोकहिताहिते नियुक्तः हरिगुरुविमुखान् प्रशास्मि मर्त्यान् हरिचरणप्रणतान् नमस्करोमि सुगतिमभिलसामि वासुदेवा दहमपि भागवते स्थितान्तरात्मा मधुवदवशगोऽस्मि न स्वतन्त्रः प्रभवति संयमने ममापि कृष्णः भगवति विमुखस्य नास्ति सिद्धिर्
विषममृतं भवतीति नेदमस्ति वर्षशतमपि ह पच्यमानं व्रजति न काञ्चन तामयः कदाचित् न हि शशिकलु सच्छविः कदाचिद् विरमति नो रवितामुपैति चन्द्रः भगवति च हरावनन्यचेता वृषमलिनोऽपि विराजते मनुष्यः महदपि सुविचार्य लोकतत्त्वं भगवदुपास्तिमृतेन सिद्धिरस्ति सुरगुरुसदृढप्रसाददौ हरिचरणौ स्मरतापवर्गहेतुः शुभमिदमुपलभ्यमानुषत्वं सुकृतशतेन वृथेन्द्रियार्थहेतुः रमयति कुरुतेन मोक्षमार्गं दहयति चन्दनमाशुभस्महेतुः मुकुलितकरकुङ्मलैः सुरेन्द्रैः सतत नमस्कृतपादपङ्कजो यः अविहतगतये सनातनाय जगति जनिं हरते नमोऽग्रजाय यमाष्टकमिदं पुण्यं पठते यः शृणोति वा मुच्यते सर्वपापेभ्यो विष्णुलोकं स गच्छति इतीदमुक्तं यमवाक्यमुत्तमं मयाधुना ते हरिभक्तिवर्धनं पुनः प्रवक्ष्यामि पुरातनीं कथां भृगोस्तु पौत्रेण च या पुरा कृता।